सुगन्धि पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाण परमेश्वरी मन्त्रपुष्पाञ्जलिं समर्पयामि मादेश्वरी गङ्गादेव्यै नमः ॐ ते दीर्घाणि प्रजनन्ति श्रीकास्तान् निभङ्गिनः देवात्मसहस्रयो गणे वधन्वानि दन्मसि नमः सर्विदार्थाय जगदाधारहितवे साष्टाङ्गोऽयं प्रणम्यस्तु प्रयत्नेन मया कृता अन्यथा शरणं नास्ति त्वमेवा शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी हस्ते जलं गृहीत्वा अनेन कृतार्जनेन पूजनेन मादेश्वरी गङ्गादेवी पूजनं प्रियतां नमः सत्याः सन्तु यजमानस्य नामाः गङ्गा माता की जय नमः पार्वती पतये